पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या नन्ननिन्द्यात् तत्व्रतं प्राणो वा अन्नम् शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितम् शरीरे प्राणप्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितम् स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नमानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नन्न परिचक्षित तद्व्रतम् आपो वा अन्नं ज्योतिरन्नादम् अप्सुज्योतिः प्रतिष्ठितं ज्योतिष्यापः प्रतिष्ठिताः तथेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं बहुकुर्वीत तद्व्रतं पृथिवी वा अन्नं ज्योतिरन् आकाशोन्नादः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ये प्रतिष्ठितम् स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या न कञ्चन वसतौ प्रत्याचक्षित तद्व्रतम् तस्मात् यया कया च विधया बह्वन्नं प्राप्नुयात् आराध्यस्मा अन्नमित्याचक्षते एतद्वै मुखतोऽन्नगुं राद्धं मुखतोऽस्मा अन्नगुं राध्यते एतद्वै मध्यतोऽन्नगुं राद्धं मध्यतोऽस्मा अन्नगुं राध्यते एतद्वा अन्ततोऽन्नगुं राद्धम् अन्ततोऽस्मा अन्नगुं राध्यते य एवं वेद क्षेम इति वाचि योगक्षेम इति प्राणापानयो कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषी समाज्ञाः दैवी तृप्तिरिति पृष्ठौ बलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीता प्रतिष्ठावान् भवति तन्मह इत्युपासीता महान् भवति तन्नम इत्युपासीता मानवान् भवति तन्नम इत्युपासीता नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासीता ब्रह्मवान् भवति तद्ब्रह्मणः परिमर इत्युपासीता पर्येण म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रिया भ्रातृं याः सायश्चायं पुरुषे यश्चाधावादित्ये स एकः स य एवम्